Oh ष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययः पुरुषः साक्षि क्षेत्रज्ञोक्षद एव च योगो योगविदाम् नेता प्रधान पुरुषेश्वरः नारसिंह बभु श्रीमान् केशव पुरुषोत्तमः सर्वः शर्वशिवस्थानुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू भूषम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मामनुस्पष्टास्थविष्ठस्थविरोध्रुवः अग्राह्यः शाश्वतकृष्णो लोहिताक्षप्रतर्तनः प्रभुदस्त्रिकबुब्धाम पवित्रम् मङ्गलम् परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधूतनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्श कृतज्ञकृतिरात्मवान् सुरेश शरणम् शर्म विश्वरेता प्रजा भवः अहसंवत्सरो व्यालप्रत्ययः सर्वदर्शनः अज सर्वेश्वर सिद्धि सिद्धि सर्वादिरच्छ्रितः वृषा कपिरमे ह्यात्मा सर्वयोगविनिश्रितः वसुर्वसुमना सत्यः समात्मा समितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिश्रवाः अमृतशाश्वतस्थानुर्वरारोहो महातपा सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृता कृतिः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः प्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदा द्विजः अनघो विजयोजेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशुर् अमोघ शुचिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्वो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी विरहा माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपु श्रीमान् अमे यात्मा महादुदिक महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्वपापद्मनाभप्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मश न शास्ता विश्रुतात्मा सुरारिहा गुरुर्गुरुतमो धामः सत्यः सत्य पराक्रम निमिषो निमिष स्रद्वी वाचस्पतिरुदारथीः अग्रणी ब्राह्मणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षस्सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः आह संवर्तको वह्नि अनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृग्विश्वभृग्विभुः सत्तर्तासत्कृतस्साधुर्जह्नोर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थसिद्धसङ्कल्पः सिद्धिः सिद्धिसाधरः वृषाही वृषभो विषु वृषपर्वा वृषोदर वर्धनो वर्धम्च विवक्श्रुति सागर है सुभुजो दुर्धरो वग् महेन्द्रो वसुद वसु नईकूपो बृहद्रूप शिपि विष्ट प्रकाशन ओजस्तेजोद्युतिधर प्रकाशात् प्रतापन ऋष्टाक्ष मंत्र चंद्रा शूर्भास्कर दुति अमृतां शुद्धवो भानु शशबिंदुसुश्वर औषधम जगदस्ते तो सत्यधर्म पराक्रम भूतभव्य भवन्नाथ पवन पावनो नल कामः कामकृत्कान्त काम कामप्रद प्रभुः युगादिकृत्य युगावत्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सह स्रजितनन्तचित् इष्टो विशिष्टशिष्टिश्च शिखण्डी नहुशोषः क्रोधः क्रोध कृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रदित प्राणप्राणदोवासवानुजः अपानिधिरधिष्ठानम् अप्रमत्त प्रतिष्ठितः स्कन्दस्कन्दधरोधुर्यो वरदोवायुवाहनः वासुदेवो बृहद्भानुर् आदिदेवः पुरन्दरः अशोकस्तार नस्तार शूर शौरी जनेश्वरः अनुकूलश्शतावर्त पद्मी पद्मनि भिक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत महतिरुद्धो वृद्धात्मा महाक्षोगरुडध्वजः अतुलशरभो भीमः सम यज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभणो देव क्षीकर्भपरमेश्वरः कर्णम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्ययस्थान संस्थानस्थानदो ध्रुवः परमस्पष्ट तुष्ट पुष्ट शुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः विरशक्तिमतां श्रेष्ठा धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राणप्राणद प्रणवक्रुतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतु सुदर्शनकाल परमेष्ठी परिग्रहः अग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानुप्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विन्नस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमक्षाम समीहनः यद्ययुज्यो महेज्यश्च क्रतुःसत्रम् सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतस्सुमुखस्सूक्ष्म सुघोषस् सुकदस् सुहृत मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्वशोऽव्यापी नैकात्मा वत्सोवत्स लो वत्स रन गर्भोधने धर्मगुप्धर्मकृधर्मी गुद्धर्म सतसक्षरम्क्षर अविज्ञाता सहस्रांशूर्धाताबस्तिलबी सत्स्त सिंह भूत महेश्वर आदिदेव महादेव देवशो देवृदु उत्तरो गोपतिर्भोक्ता ज्ञानगम्य पुरातन शरीरभूतभृोक्ता कपींद्रो भूरी दक्षिण सोमपोमृतपस्ोम पुर जित्पुर विनयोजय सत्यसन्धो दा रस्सात्त्वताम् पतिः जीवो विनयिता साक्षि मुकुन्दोमितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयुन्तकः अजो महार्ह स्वाभाव्यो जिता मित्रप्रमोदनः आनन्दोनन्दनोनन्दः सत्यधर्मात्रिविक्रमः महर्षि कपिलाचार्या कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशिङ्गकृतान्तकृत महावराहो गोविन्द सुषेन कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधास्वाङ्गोजितकृष्णो धृतसङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भग आनन्दी वनमालीहलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वाखण्ड परशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरयोर्निजः त्रिसामासामगस्सामन्निर्वाणम् भेषजम्भिषक् सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्ग शान्तिदिसृष्टा कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवित्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत् सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीदश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्ष स्वङ्ग शतानन्दो नन्दि ध्येयात्मा सङ्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतःश्चक्षुर् स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मान् अर्चित कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरत प्रद्युम् विक्रमः कालनेमी निहावीर शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवक्केशिहा हरिः कामदेव कामपाल कामि कान्तकृतागमः अनिर्देश्य वपुर्विष्णु वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म वृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मवृद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्ण पूरयिता पुण्य पुण्यकीर्तिरणामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठ यदुश्रेष्ठः सन्निवासस् मुनः भूतावासो वासुदेवः सर्वा सुनिलयोर्नलः दर्पहा दर्पदोदुप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तिमूर्तिर् अमूर्तिमान् अनेकमूर्तिर् अव्यक्त शतमूर्तिर्शताननः एको नैकस्य स वक्कः किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेम ङ्गो वराङ्गश्चन्दना गदी वीरः विषमशून्यो भृता शीरशलश्चलः अमानीमानदोमान्यो लोक स्वामी त्रिलोकधृक् सुमेधाधजोधन्य सत्य धराधर तेजो वृषोद्युतिधर सर्वशस्थतांबर प्रग्रहो निग्रहो व्यग्रो नईक शृंगो गदाग्रज चतर्मूर्तिर्बाहशत्यूहश चतुर्गति चतुरात्मा चतुर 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 चतुर्भव चतुर्वेद विदेक समर्तो निवृत्तात्मा दुर्जयो दुर दुरतिक्रम दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंग सुतंतु स्तंुवर्धन इंद्रकर्मा महा कर्माकृत कर्माकृतागमःमः उभव सुन्दर सुन्दो रत्ननाभ सुलोचनः अर्कोवाचस्तन शृङ्गी जयन्तः सर्वविद्ययी सुवर्णबिन्दुराक्षोभ्यः सर्ववागीश्वरेश्वरः महारृदो महाकर्तो महाभूतो महानिधिः कुमुद कुन्दर कुन्द पर्चन्यपावनो निलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभ सुभृतसिद्धशत्रुजिश्छत्रुतापनः सहस्राची सहस्राचि सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिर् अनुगोचिञ्च्यो भयकृभयनाशनः अनुबृहत् कृशस्थूलो गुणृन्निर्गुणो महान् अदृतस्वधृतस्वास्य प्राग् ो वंशवर्धनः भारभृत्कतिथो योगी योगिशः सर्वकामदः आश्रमश्रमनश्राम सुपर्नो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियतानियमो यमः सत्त्ववांसात्मिकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियाहोर्ह प्रियकृत्रीतिवर्धनः विहाय सगति्योतिर्सुचि भुग् विभु रवर्विरोचन सूर्य सविता रोचन अनंतो हूत भुगभोक्ता सुखदो नैकजोग्रज अर्षी लोकाधिष्ठानभुत सना सनातनतम कपिल स्वस्ति, स्वस्ति स्वस्ति, स्वस्ति दक्षिण अरौद्र कुंडली चक्री विक्रम शासन विवत्तमो वीतभय पुण्यश्रवणकर्तन उत्तारणों दुष्कृति पुण्यो दुस्वननाशन वीरहार्क्षण सतो जीवन पर्यवस्थि अनंतो नीजित मनुर्भयापह चतुरक्षो विदिशो व्यादिशो दिश अनाभूर्भु लक्ष्मी सुवीरोचिराद जन नो जन जन्मादि भीमो भीम पराक्रम आधारनिलयोधाता पुष्पास प्रजागरः ऊर्ध्वगः सत्पथाचार प्राणदप्रणवप्पनः प्रमाणम् प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वम् तत्त्वविदेकात्मा जन्म मृत्युचरातिगः भूर्भुवस्वस्थनुस्तारः सविता प्रापितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञा गो यज्ञवाहनः यज्ञभृद्यज्ञ कृत्यज्ञी यज्ञ भोग्यज्ञसाधनः यज्ञात कृत्यज्ञगुह्या मन्नमन्नादये वच आत्मयोनिस्वयम् जातो वैखानसामगायनः देवकीनन्दनसृष्ठा क्षितिशक्पापदाशनः शङ्क बृन्नन्दकीचक्री शाङ्क धन्वा गदाधरः रथाङ्गपानि रक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति वनमाली गदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो भिरक्षतु विष्णुर्वासुदेवोभिरक्षतु वनमालीगदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो भिरक्षतु विष्णुर्वासुदेवोऽभिरक्षतु वनमालीगदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो भिरक्षतु वासुदेवो भिरक्षतु ॐ नम इति